देखाउनुपर्छ। अरू रोडहरू। सिधै पथुको रोड काटो। विद्यालये सरस्वती पूजा पूजा नमस्कार करो। जसरी बज्यो धरून वर्षाटी भात घातलं। ତଳକୁ ଆସିକି ବସୁନ, ଠାକୁର ନମସ୍କାର କରିବ। ବାବୁ ଭଳିଆ ପହଞ୍ଚିବା ଦବ। ସାନୁ। ମୋତେ କହିଲୁନୁ କେତେବେଳେ ଘରକୁ ଗଲୁ? ମୋ ଫୋନ୍ ଟାଣିଲା ରଡ଼ା ତ ସେତେବେଳେ କହିଲି ନା, କହିବି ମୋତେ ଗଲାବେଳେ। ଝିପି ଦେଇ। पुष्पं नमः। ଏଇ ବାବୁ, ପାଟି କରନ୍ତୁ, ଠାକୁର ଡାକିବେ। धूपं नमः। Happy. ସେଇଆକୁ ଲୋକ ଯାଉଥିଲେ ମେଞ୍ଚେ କରି। ମୁଁ ଏଇନି କ'ଣ ଦୌଡ଼ିବାକୁ ଯାଉଛି? କହୁନାହାନ୍ତି, ଘରେ କ'ଣ ହେଇଗଲା? ରାନୀପଟେ, ରାନୀପଟେ। इह लोके अपरायतः। ଆଜ୍ଞା କୁହ। এই শুনলো পাগল। এই তো গপ কম কর। ଡବାରେ ଆଉ ଘିଅ ରହିଲା କି? ସେ ଡବାଟା ଟିକେ ଦେଖେଇ ଦଉନାହାନ୍ତି ପରା। ସେ ଦୂରେଇ ଦେଖୁ। ହଁ, ହେଇଯିବ ହେଇଯିବ। ଭାଲେଣ୍ଟାଇନ୍ ଡେ ଉଇସ୍ କରୁଛି ଏଇ ଦିଅନ୍ତୁ ନା ଆଉ। ହଁ, ତମ ଦିଟା ମାରିଛନ୍ତି, ଆମ ଦିଟା କହୁଛି। ଏଇ ଅଞ୍ଜଳି। पार्वती पादासनं स्वाहा, पार्वती नामाग्ने पाद्यं स्वाहा, पार्वती नामाग्ने अर्घ्यं स्वाहा, पार्वती नामाग्ने भूतप्रस्तावगुणनैवेद्यं स्वाहा। ॐ प्रजापते स्वाहा, इदं प्रजापते पूर्वाधार, इन्द्राय स्वाहा, इन्द्राय दक्षिणाधार, सोमाय स्वाहा, इदं सोमाय पश्चिमाधार, अग्नये स्वाहा, अग्नये उत्तराधार, अन्तरिक्षाय स्वाहा, अन्तरिक्षाय मध्यमाधार। ଭାଇ, ନୂଆ ଫୋନ ଗୋଟେ ଭଲ ଫଟୋ ଉଠା, ଗ୍ରୁପରେ ଛାଡ଼ିବା। ସରସ୍ୱତୀ ପୂଜା ओम भुवः स्वाहा देवा, ओम स्वः स्वाहा स्वाहा, ओम भुवः भुवः स्वाहा, भुवः भुवः स्वाहा। ପାଣି ଦେଇଦେବ, ଧର ଟିକେ। এটা ভিডিও করছি না, ভিডিও করছি না, এই মামা। ভিডিও করছি না। মামা। হ্যাঁ। এই ମାମା ନା, ମାମା ନା, ଭାଇ ଲାଷ୍ଟ ସାଙ୍ଗରେ ହାତ ଯୋଡ଼ିକି ବସିବା। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो येन प्रचोदयात् स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो येन प्रचोदयात् स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो येन प्रचोदयात् स्वाहा। ओम तद्विष्णु परब्रह्म पद सदा स्वाहा। ओम तद्विष्णु परमं पद सदा स्वाहा लक्ष्मीनारायणाय। ओम तद्विष्णु परमं पद सदा लक्ष्मीनारायणाय। ओम राम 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 श्री राम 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 देव स्वाहा गणपतिदेवाय। ओम क्लीं कृष्णाय गोविन्दाय वल्लभाय स्वाहा जगन्नाथाय। ओम शांति प्रयच्छतु। नमो ब्रह्मदेव ब्राह्मणाय कृष्णाय गोविन्दाय नमो नमः गोविन्दाय स्वाहा। देवकृष्ण ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता हेधाता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता हेधाता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता सरस्वती नमः नमः। ओम पावकानां सरस्वती पुनर्जगेन्द्रियावसु स्वाहा। इदं सरस्वती सरस्वती नमस्तामि चेतना सुतिसंहिता खण्डसंहिता सरस्वती नमः नमः। सरस्वती महाकाली महाकाली महालक्ष्मी महालक्ष्मी महाकाली स्वाहा ओम महालक्ष्मी स्वाहा ओम महासरस्वती स्वाहा। सप्तमातुका भूमे संतुष्टो भवाः। ओम ब्राह्मी नमः ओम वैष्णवे नमः ओम कौमारी नमः ओम वाराही नमः ओम महाकाली नमः ओम महालक्ष्मी नमः ओम महासरस्वती नमः। नमः भूमे संतुष्टो भवाः। कौन कौन व्रत? हाँ एଠି ହଁ ମିଳିବ ନା, ସେ ଠାକୁର ସାମଗ୍ରୀ ବିକେ। ओम अम्बिकम्मालि मालकसत्र सहस्रनाम स्वाहा। सहस्रदेवी। ओम कमलाभिकं मार्गमानतिकसनं सहस्रशतं स्वाहा स्वाहा देवी। ओम मार्गमानतिकसनं स्वाहा देवी। ओम ज्योतिरामि चन्द्रने सहाय तारिणी देवी। ओम जगरामि चरमिदं तत्र सहाय तारिणी देवी। ओम जगरामि चरमिदं तत्र जामि सहाय तारिणी देवी। ओम नमस्ते ब्रह्मणोपदेशनाय नमः सहाय भवनाथेश्वराय। ओम नमस्ते ब्रह्मणोपदेशनाय नमः सहाय नमोत्तरेश्वराय। ओम नमस्ते ब्रह्मणोपदेशनाय नमः सहाय नारायणेश्वराय। ओम नमस्ते ब्रह्मणोपदेशनाय नमः सहाय नमोत्तरेश्वराय। ओम नमस्ते ब्रह्मणोपदेशनाय नमः सहाय सोमनाथाय। सोमनाथाय ओम देवता पूर्णे संतुष्टो भव। ओम गंगाय स्वाहा। ओम यमुनाय सरस्वती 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 धात्रे सरस्वती विधात्रे सरस्वती शंखाय शंखाय पद्महे पद्महे नातंगे सहस्र नातंगे विश्वनाथंगे सहस्र विश्वनाथंगे जहरे सहस्र ओम पन्नादि श्रेष्ठकृते सहायं श्रेष्ठकृते श्रेष्ठकृते सहायं श्रेष्ठकृते। ବସିଲା ଧୂଆଁ ହେଲେ ବସି ହବ ନା ପଳେଇବ ଧୂଆଁ କିଏ ଲଗେଇ ଦେଲା ପୂଜା କରି ଓଇ ଧୂଆଁ ଲଗେଇ ଦେଲା ଆଗାଡ଼ି ଆଗାଡ଼ି କାଶ ଫାଶ ହେଇକି ବାସୁ। ମୁଁ ଲଗେଇ ଦେଇଥିଲି ବସି ପାରିବନି ନା। ଯଦି ଆଖିରୁ ପାଣି ଗଲା ତ ଗୋଟେ କଥା, ଯଦି କାଶ ଉଠିଗଲା ଆଉ ପ୍ରତିପଦସି ପ୍ରତିପଦତ୍ୱା ନୋପଦସି ନୋପଦେତ୍ୱା ସମ୍ପଦସି ସମ୍ପଦେତ୍ୱା आदौ जगत्पादतले कदेशे जनाभिदेशे मुखमण्डलेन सर्वाङ्गदेशे सविसवतवारं स्वप्रकाशो महाज्योति सर्वत्र तिमिरापः सहसा ज्योतिर्दीपोऽयं प्रतिगुह्यतं कर्पूरगौरं करुणावतारं। ଭାଇ। ବ୍ୟସ୍ତ ହୋନା, ବ୍ୟସ୍ତ ହୋନା, ମୁଁ ରହୁଛି। उच्चभरणमिताङ्गे सन्निषणं सितादे इदकरकमलोद्ये लेखनी पुस्तकश्री सकलविभूषिद्धो पार्थवर्गदेवता नमः। याकुन्दन्दुसारहारधवळा जास्वेदपद्मासन जावीनावरदण्डमण्डितकरा जासुर्प्लवस्रान्वित या ब्रह्माजलशङ्करा बहुजभेदेभिः सदा वन्दिता श्यामा पातु सरस्वती भगवती निःशेषजाढ्या। अर्जलपूरितलोचनधारे स्तनजुगशोभितमुक्ताहारे वीणापुस्तकरञ्जितहस्ते भगवति भारति देवि नमः। ऐले सरस्वति निर्मलवर्णे रत्नविभूषितकुण्डलकर्णे वारे गजमति मुक्ताहार दीयमा सरस्वति विद्याभण्डार। रत्नैकपितमासनं हिमलये स्नानगजदीगम्बरं नानारत्नविशोभितं मुखमदं मुदाङ्कितचन्दनम् दीपं द्रवदयानिधेदव विभो पूजागृहाणं प्रभु सौवर्णे मणिकण्डरत्नरजते पात्रे कृतं पायसं भक्षं पञ्चभिदं पयोदधियतं ब्रह्माफलमुपाचकं साकान्नामोदनजलमृतिकरं कर्पूरखण्डजलं ताम्बूलं मनसा मया विरचितं भक्ष्यं प्रभु स्वीकुरु। सत्यं कामयोजुगजनकं चादरसकं निर्मलं घण्टाभिमृदङ्गकाहकलाकिकञ्चनोचनकथा षष्ठाङ्गे प्रणते स्तुतिर्बहुविधा एतत् समाचारमया संकल्पेन समर्पितं नवयोः पूजागृहाणं प्रभु मन्त्रहीनं क्रियाहीनं परिपूर्णं तदा। तुम्ही आता की नमस्कार करू। त्वमेव माता पिता त्वमेव वेदा।